महाभाष्ये अनेके विचाराः समागताः। भवन्तः जानन्ति यत् महाभाष्ये दशोत्तरशतसूत्राणि प्रत्याख्यातानि सन्ति। प्रत्याख्यानशब्दस्य तावत् वाचस्पत्यकोशे निराकरणमिति अर्थः दत्तः वर्तते। एवं शब्दकल्पद्रुमे निराकरणं, निरसनं, प्रत्यादेशः, निराकृतिः एते अर्थाः तत्र अमरकोशेऽपि कथिताः सन्ति। प्रत्याख्यानं, निरसनं, प्रत्यादेशो, निराकृतिः एवं रूपेण तत्र प्रत्याख्यानशब्दविषये अर्थाः दत्ताः सन्ति। प्रत्याख्यायते इति प्रत्याख्यानं भावे लुटि सति प्रत्याख्यानशब्दः निष्पद्यते, अथवा आख्यायते इति आख्यानं प्रतिगतम् आख्यानम् इति प्रत्याख्यानम् इत्यपि व्युत्पत्तिः कर्तुं शक्यते। सामान्येन प्रत्याख्यान समये तत्र कात्यायनः महाभाष्यकारश्च कया रीत्या प्रत्याख्यानं कुरुतः इति विषये किञ्चित् स्थालिपुलाकन्यायेन विचारः करणीयः भवति। यतोहि सूत्राणां प्रत्याख्यानम् एतौ एव कुर्वतः तत्र अन्ये केचन एतस्मिन् विषये न विचारयन्ति। तत्र तावत् कात्यायनः यदा कस्यचित् सूत्रस्य प्रत्याख्यानं विदधाति अनारम्भो वा एवं रूपेण वदति, यथा न धातुलोपार्धवतिक इति कथितं वर्तते। एवमेव तत्र सूत्राणां प्रयोग निराकरण विषयेऽपि कथयति। यदा दीधि वेविटाम् इति सूत्रे दीधिभ्योश्छन्दो विषयत्वात् दृष्टानुविधित्वाच्च छन्दस्य छन्दस्य दीधे ददीधयुः इति गुणदर्शनाद् अप्रतिषेधः। अप्रतिषेध इति कृतेन तत्र तस्य निराकरणं क्रियते सूत्रस्य। एवं तदर्थं वर्तते। एवमेव तत्र ज्ञापकात् अपि कथयति। यथा बहुगुणपतुट् संख्या इत्यादि सूत्र विषये अपि तत्र प्रत्याख्यानं विदधाति। यद् बहुवादीनाम् अग्रहणं ज्ञापका सिद्धम् इति रूपेण एवं रूपेण कात्यायनस्य कथनं वर्तते। एवमेव भाष्यकारः अपि तत्र कथयति। तत्र भिन्नरीत्या तत्र प्रदर्शनमिति प्रत्याख्यानं वदति। नाज्जलौ इति प्रत्याख्यान विषये तत्र सिद्धमनस्त्वात् इति ब्रूते कात्यायनः। तस्य व्याख्यानं तत्र भाष्यकारः ईषद् विवृत यत् प्रयत्नमन्तस्थानां मत्वा सूत्रस्य प्रत्याख्यानं विदधाति इति चर्चा तत्र आसगता वर्तते। एवं महाभाष्यकारः अयं योगः शक्यमकर्तुम् एवं रूपेण तत्र प्रत्याख्यानं विदधाति। दीधिवेविटाम् इति सूत्रे तथा लिखितमस्ति। एवमेव तत्र अनारम्भो वा पुनरस्य योगस्य न्यायः एवं रूपेण न धातुलोपयार्धोतिके इति कथनं वर्तते। न बहुव्रीहौ इति गोनर्दीयस्त्वाः अकस्वरौ तु कर्तव्यौ प्रत्यङ्गं मुक्तसंशयौ त्वत्कपितृको मत्कपितृ इत्ये भवितमिति पाठात् वा एतत्सिद्धम् इत्यादि विवेचनेन तत्र तहितश्चासर्विभक्ति कृण्वे जन्ताः क्तातोऽसन् कसुनः इति सूत्रत्रयं प्रत्याख्याति भाष्यकारः। एवं रूपेण विचारः तत्र वर्तते। एतस्मिन् विषये विचारणीयं यत् प्रत्याख्यान विषये आचार्याणां मुख्या धारणा का विद्यते। कां धारणामादाय तत्र आचार्याः कात्यायनः अथ च भाष्यकारः सूत्राणां प्रत्याख्यानं कुर्वन्ति। तत्र पूर्वं कात्यायन विषये वदामः। कात्यायनः तावत् सूत्रघटकवर्णपदयोः उच्चारणं विनैव चेत् प्रयोगाः सिद्ध्यन्ति केनचिदुपाय विशेषेण तर्हि तदुच्चारणं न करणीयम् एवं मत्वा तत्र प्रत्याख्यानं। किन्तु यदा तत्सूत्रादिकं विना कस्यापि तत्र प्रयोगसिद्धिः कथमपि न भवितुमर्हति चेत् तदा अवश्यं करणीयं भवति। यथा अनेकमन्यपदार्थ इत्यनेनैव सिद्धे सत्यपि संख्यया व्यासन्नादूराधिक संख्या संख्ये दिङ्नामानन्तराले तत्र तेन यदिति स्वरूपे तेन सहेतुर्योगे एतानि सूत्राणि न प्रत्याख्यायन्ते। तेषां शेषाद् विभाषा इति सूत्रप्राप्तस्य समासान्तकप्रत्ययस्य तेषाम् उदाहरणे वरणाय तेषाम् आवश्यकता विद्यते इति प्रतिपादितं। तत्र वार्तिकं वर्तते। मत्वरथे वा पूर्वस्य योगस्य विधानात् कपभावार्थो वा इति वार्तिकद्वयेन तेषां सूत्राणां तत्र स्वीकरणं विदधाति कात्यायनः। तेन ज्ञातं भवति यद् वार्तिकार उच्चारणकृत गौरवम् अधिकं मन्यते प्रतिपत्तिगौरवापेक्षया इति तात्पर्यं वर्तते। महाभाष्यकारस्य प्रत्याख्यान विषये कं सिद्धान्तं मन्यते इत्यविवेचनीयमस्ति। महाभाष्यकारः ऋलृक् इति सूत्रव्याख्यावसरे लृकारोपदेशस्य यानि प्रयोजनानि समुपन्यस्तानि तानि सर्वाणि निराकृत्य
अन्ते कथयति रवत् प्रतिषेधाच्च इति वार्तिक व्याख्यानावसरे भाष्यकारः प्रतिपादयति रवत् प्रतिषेधाच्चैतत् सिद्ध्यति गुरोरवत इति वक्ष्यामि यदि अरवत इत्युच्यते होत्रीकारः अत्र न प्राप्नोति गुरोरवत ह्रस्वस्येति वक्ष्यामि स एव सूत्रभेदेन लिकारोदेशः पुलताद्यर्थः सन् प्रत्याख्यायते सैषा महतो वंशस्तम्भाल्लट्वानुकृष्यते इति समाहितवान्। एतद् ग्रन्थस्य व्याख्यानं कुर्वन् कैयटः कथयति वार्तिककारस्य लिकार प्रत्याख्यानं निष्प्रयोजनम् इति वदति। एवमेव नागेशभट्टः कथयति यथा महतो वंशस्तम्भाल्लट्वानुकर्षणमयुक्तमेवं लिकार प्रत्याख्यानमिति गम्यते तदाह निष्प्रयोजनमिति सूत्रभेद परिकल्पनं विना क्लृप्त शिखे प्लुत साधनस्य अशक्यत्वात् निष्प्रयोजनमित्यर्थः। अनेन विवेचनेन सिद्ध्यति भाष्यकारः उच्चारण कृत गौरवापेक्षया प्रतिपत्ति कृत गौरवम् अधिकं मन्यते। अर्थात तत्र बहुभिः तर्कैः युक्तभिः कदाचित् सूत्राणां तद्घटक वर्णपदानां वा प्रत्याख्यानं भवितुमर्हति, किन्तु सूत्र प्रत्याख्यान उच्चारण कृत गौरवं प्रतिपत्ति गौरवापेक्षया अधिकं मत्वैव भवितुमर्हति, अन्यथा प्रत्याख्यानं न भवितुमर्हति कस्यचित् सूत्रस्य। महाभाष्यकारः अत्रत्य महाभाष्यग्रन्थेन प्रत्याख्यान विषयकं सिद्धान्तमत्रैवं रीत्या प्रदर्शितवान्। फलतः कुत्रापि अन्यत् प्रत्याख्यान विषये न किमपि अतिरिक्तं स्वविचारेण स्पष्टयति। अनेन लृगार सूत्र भाष्य प्रामाण्येन ज्ञायते यद् भाष्यकारः कस्यचिदपि सूत्रस्य प्रत्याख्यानं यत् प्रस्तौति तत् सम्मतं नास्ति, केवलं विचार प्रदर्शन रूपं वर्तते। इत्यस्मिन् विषये अग्रेपि वदामः। अतएव यमगणनमित्यत्र मकारानुबन्ध प्रत्याख्यानवसरेपि न किमपि समादधाति तत्स्वीकारपक्षे। महाभाष्यकारः भगवतः आचार्य पाणिनेर विषये महतीं श्रद्धां धारयति। अतएव वृद्धिरादि सूत्र भाष्ये स्वाभिप्रायं प्रस्तौति भाष्यकारः प्रमाणभूत आचार्यो दर्भपवित्रपाणिः शुचावकाशे प्राङ्मुख उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्राशक्यं वर्णेनाप्यनर्थकेन भवितव्यं किं पुनर्यथा सूत्रेण इति। एवमेव इको सूत्र भाष्येपि भाष्यकार तत्र पाणिनेः सूत्र विषये प्रतिपादयति भाष्यकारः नित्ये च यः शाकल भाक् समासे तदर्थमेतद् भगवांश्चकार सामर्थ्य योगान्नहि किंचिदस्मिन् पश्यामि शास्त्रे यदनर्थकं स्यात्। संपूर्णे महाभाष्य व्याख्याने कैयटः प्रायः महाभाष्यकार वचनानि प्रत्याख्यान सूत्र विषये तथैव यथाभाष्यं व्याख्या स्वमतं न प्रस्तौति कुत्रापि, किन्तु तत्र सामर्थ्य योगादिति भाष्य ग्रंथं व्याचक्षाणः कथयति शास्त्र सामर्थ्यात् सूत्र व्याख्यानात् न किंचित पदमात्रमपीह अनर्थकमित्यर्थः इति कैयटस्य कथनं वर्तते। अत्र नागेश भट्टोपि तथैव प्रतिपादयति, कथयति सुखीयां मुख्य धारणामत्र प्रस्तौति पदमात्रमपीति यत्र तु प्रत्याख्यायते तत्र स्पष्ट प्रतिपत्त्याद्येव प्रयोजनम्। प्रत्याख्यानं तु तत्सामर्थ्याद्याश्रयणेन शुष्कतर्कैः विरुद्ध कल्पना करणाभावाय इति द्रष्टव्यम् एवं प्रयोजन कथनेपि बोध्यमिति भावः। अनेन भाष्य ग्रंथेन एतत् स्पष्टं भवति यत् सूत्राणां सूत्रघट वर्णपदानां वा प्रत्याख्यानं कात्यायनेन महाभाष्यकारेण वा तर्कैः सूत्रन्यासैः लौकिक प्रयोगैः तर्कद्वारा प्रयोजननिराकरणश्च क्रियते तत्केवलं भिन्न रीत्या विचार प्रदर्शन परमेव विद्यते, न तु तेषां दृष्ट प्रयोजन परकत्वं निरसन परकमस्ति। संभवति दृष्टफलगत्वे दृष्टफलकल्पनाय अन्यायत्वात् इति न्यायस्य जागरूकत्वात्। अतएव नागेश भट्टोपि तत्र फलन्त्यं सूत्रे वक्ति सति संभवे दृष्टद्वारैव अंगानाम् अदृष्टार्थत्वम् इति तदाशयः इत्युक्तवान् शेखरे। वस्तुतस्तु उच्चारणकृत गौरवमेव गौरवं मन्यते न तु प्रतिपत्तिकृतं गौरवं गौरवं भवति इति न कश्चन सिद्धांत पूर्वसूरिभिः संस्थापितः। प्रतिपत्ति गौरवमपि तैः तथैव आद्रियते। अतएव नागेश भट्टः प्रतिपादयति हलन्तमिति सूत्रे
नहि वर्णाभिव्यक्ति जनक कंठाद्यभिघात गौरवमेव आदर्तव्यम न तो ज्ञान जनक मनोव्यापार गौरवमिति राजाज्ञास्ति। अर्थात सर्वेषु प्रत्याख्यातेषु सूत्रेषु सूत्र घटक वर्णपदेषु वा अयमेव सिद्धांतो अंगीकरणीयः। यद्य प्रदत्त शुष्कतरकैः प्रत्याख्यानेन कंठतालवाद्यभिघात कृत गौरवं भवति तथापि तेषां प्रत्याख्यानाय या महती प्रतिपत्तिः विधतर्कैः प्रदर्श्यते तया तदपेक्षया ज्ञानजनक मनोव्यापार रूपं यद् गौरवं तत्तु महद्गौरवं भवति। फलतः तेषां प्रत्याख्यानस्य अपेक्षया तत्स्वीकारे एव आवश्यकः इति स्वीकरणीयम्। सकल सूत्र वृत्तिकारः काशिकाकारः अपि उच्चारणकृत गौरवापेक्षया प्रतिपत्तिकृत गौरवम् अधिकं मन्यते। सः तत्र यमगणनमिति सूत्रभाष्ये सूत्रव्याख्याने कथयति केचित्तु सर्वाण्येतानि प्रत्याहार ग्रहणानि यकारेण भवन्तीति मकारानुबन्धं प्रत्याचक्षते तथा च सति गमह्रस्वादिति गमन नित्यम् इत्यत्रागमिनोर्झभोरभावादागमाभाव प्रतिपत्तौ प्रतिपत्ति गौरवं भवति इति काशिकाकारस्य कथनं वर्तते। एवमेव हरदत्तोऽपि एतस्मिन्नेव व्याख्याने कथयति यद्यागमिनोरभावस्तर्हि तत्र त्रयः आगमिनः पंचागमः वैषम्यात् संख्यानुदेशो न स्यात् नैष दोषः यथा संख्यम् इत्यत्र प्रमिति दशायां निर्देशगत संख्या साम्यम् आश्रियते न त्वनुष्ठान समये प्रयोगतमिति चोद्य परिहारयोः क्रियमाणयोः प्रतिपत्ति गौरवं भवति इत्यर्थः। न्यासकारपि तथैव वदति अत्र। स कथयति येषां तावत् आगमनागमिनः सन्ति तेषां यथा संख्यं भविष्यति झकार भकार तु पदान्तावगमिनौ न स्तः आगमवपि न भविष्यति इति पुनः परिहारो वाच्यः। एवं अनेक चोद्य परिहारेणागमिनोर्झभोरभावात् धेतोरागमाभाव प्रतिपत्तौ साध्यायां महाप्रतिपत्ति गौरवं भवेत् तस्मादयुक्तं मकार प्रत्याख्यानमिति। अत्र महाभाष्यकारस्य तत्र एके महान्तः टीकाकारः सन्ति शिवरामेन्द्र सरस्वती महाभागाः। ते तत्र तेषां तत्र रत्नप्रकाशटीका वर्तते। तेऽपि तथैव कथयन्ति यमगणनानाम् इति सूत्रस्थ महाभाष्य ग्रन्थ व्याख्यावसरे यमन्ताड्डः इत्यत्र अयन्ताड्ड इत्युक्ते बाहुलकात् झकार भकारान्ताड्ड प्रत्ययो न भविष्यति इति न दोषः। तदेवं प्रतिपत्ति गौरवांगीकारेण अर्धमात्रालाघवेन मकारोनुबन्ध प्रत्याख्यातो भगवता भाष्यकृता। सर्वज्ञ शिखामणेर्महादेवस्य मकारमनुबन्धतो अयमभिसन्धिः प्रतिपत्त्यर्थत्वात् शास्त्रस्य प्रतिपत्ति सौकर्यं यथा भवति तथैव किंचित् गौरवमप्याश्रित्य शास्त्रं प्रणेयम्। व्याख्यानतो विशेष प्रतिपत्ति नत्वगति गति अन्यथा प्रशोदरानि यथोपदिष्टम् इत्येतावदेव शास्त्रं स्यात्। एवं रूपेण प्रत्याख्यानं विदधाति तथैव न धातुलोप आर्धातुकम् इति सूत्र विषयेपि तत्प्रत्याख्यानं निराकरोति शिवरामेन्द्र सरस्वती। एवं अत्र सूत्र प्रत्याख्यान विषये तत्र भर्तृहरिः दीपिकायां भट्टो दीक्षित शब्दकौस्तवे एतौ तत्र यथा भाष्यं तथा ते एतौ तत्र व्याख्यानं कुर्वतः तथापि महाभाष्यसिद्धान्त एव यद्यनयोः सिद्धान्तस्तर्हि मन्ये एताववित्तया रीत्या प्रत्याख्यान सूत्राणां सिद्धान्ततः नाङ्गीकुरुता इति वक्तुं शक्यते। क्वचित् तु कैयटोपि महाभाष्यकृत व्याख्यानं निराकरोति यथा उपसर्जनं पूर्वम् इत्यत्र। सः कथयति तत्र यदा उपसर्जनं पूर्वम् इत्यस्य प्रत्याख्यानं भवति तस्मिन् विषये कैयटः कथयति अबुध भ्रांति निराकारणायाश्रितमेव इत्यर्थः। इत्थं नागेषु भिन्ना बहवो मनीषिणः नाङ्गीकुरु प्रत्याख्यानम् अत्रैव विरम्यते। सर्वेभ्यो नमः।